जगतं प्रवेशं वाराणसीपुरपतिं भज विश्वनाथं रागादिरोषरहितस्वजनानुरागं वैराग्यशान्तिनिलयं गिरिजासहायं माधुर्यधैर्यशुभगं गरणाभिरामं वाराणसीपुरपतिं भज विश्वनाथं वाराणसीपुरपतेस्तवनं शिवस्य व्यासोक्तमस्तकमिदं पठिता मनुष्य विद्यां श्रियं विपुलसौख्यमनन्तः कीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम् विश्वनाथास्तकमिदं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारं एकवीवं शिवार्पणं त्रिशाखैः देवपत्रैश्च अच्छिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकवीवं शिवार्पणं कोटिकन्या महादानं तिलपर्वतकोटयः काञ्चनं शैलदानेन एकवीवं शिवार्पणं काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकवीवं शिवार्पणम् इन्दुवारे व्रतं स्थित्वा निराहारो महेश्वर नक्तं हौष्यामि देवेश एकवीवं शिवार्पणम् रामलिङ्गप्रतिष्ठा च वैवाहिककृतं तथा तटाकादि च सन्तानम् एकवीवं शिवार्पणम् अखण्डबिल्वपत्रं च आयुतं शिवपूजनं कृतं नाम सहस्रेण एकवीवं शिवार्पणम् उमया सह देवेश नन्दिवाहनमेव च भस्मलेपन सर्वाङ्गम् एकवीवं शिवार्पणम् सालग्रामेषु विप्राणां तटाकं दशकूपयोः यज्ञकोटिसहस्रस्य एकवीवं शिवार्पणम् दन्तिकोटिसहस्रेषु अश्वमेधशतक्रतौ कोटिकन्या महादानम् एकवीवं